ओम नमो भगवते वासुदेवाय। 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 धृतराष्ट्र उवाच। धृतराष्ट्र उवाच। धृतराष्ट्र उवाच। धर्मक्षेत्रे कुरुक्षेत्रे। धर्मक्षेत्रे कुरुक्षेत्रे। धर्मक्षेत्रे कुरुक्षेत्रे। समवेतायुयुत्सवः। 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 मामकाः पाण्डवाश्चैव। मामकाः पाण्डवाश्चैव। मामकाः पाण्डवाश्चैव। किमकुर्वत सञ्जय। किमकुर्वत सञ्जय। किमकुर्वत सञ्जय। सञ्जय उवाच। सञ्जय उवाच। सञ्जय उवाच। दृष्ट्वा तु पाण्डवानीकम्। दृष्ट्वा तु पाण्डवानीकम्। दृष्ट्वा तु पाण्डवानीकम्। व्यूढम् दुर्योधनस्तदा। व्यूढम् दुर्योधनस्तदा। व्यूढम् दुर्योधनस्तदा। आचार्यमुपसङ्गम्य। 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 राजा वचनमब्रवीत्। राजा वचनमब्रवीत्। राजा वचनमब्रवीत्। पश्यैताम् पाण्डुपुत्राणाम्। पश्यैताम् पाण्डुपुत्राणाम्। पश्यैताम् पाण्डुपुत्राणाम्। आचार्यमहतीम् च मोम्। आचार्यमहतीम् च मोम्। आचार्यमहतीम् च मोम्। व्यूढाम् द्रुपदपुत्रेण। व्यूढाम् द्रुपदपुत्रेण। व्यूढाम् द्रुपदपुत्रेण। तव शिष्येण धीमता। तव शिष्येन धीमता। तव शिष्येन धीमता। अपर्याप्तम् तदस्माकम्। अपर्याप्तम् तदस्माकम्। अपर्याप्तम् तदस्माकम्। बलम् भीष्माभिरक्षितम्। बलम् भीष्माभिरक्षितम्। बलम् भीष्माभिरक्षितम्। पर्याप्तम् त्विदमेतेषाम्। पर्याप्तम् इदमेतेषाम्। पर्याप्तम् इदमेतेषाम्। बलम् भीमाभिरक्षितम्। बलम् भीमाभिरक्षितम्। बलम् भीमाभिरक्षितम्। तस्य सञ्जनयन् हर्षम्। तस्य सञ्जयन् हर्षम्। तस्य सञ्जयन् हर्षम्। कुरु वृद्धः पितामहः। कुरु वृद्धः पितामहः। कुरु वृद्धः पितामहः। सिंहनादम् विनद्योच्चैः। सिंहनादम् विनद्योच्चैः। सिंहनादम् विनद्योच्चैः। शङ्खम् दद्मौ प्रतापवान्। शङ्खम् दद्मौ प्रतापवान्। शङ्खम् दद्मौ प्रतापवान्। ततः श्वेतैर्हयैर्युक्ते। ततः श्वेतैर्हयैर्युक्ते। ततः श्वेतैर्हयैर्युक्ते। महति स्यन्दने स्थितौ। महति स्यन्दने स्थितौ। महति स्यन्दने स्थितौ। माधवः पाण्डवश्चैव। माधवः पाण्डवश्चैव। माधवः पाण्डवश्चैव। दिव्यौ शङ्खौ प्रदद्मतुः। दिव्यौ शङ्खौ प्रदद्मतुः। दिव्यौ शङ्खौ प्रदद्मतुः। पाञ्चजन्यम् ऋषिकेशो। पाञ्चजन्यम् ऋषिकेशो। पाञ्चजन्यम् ऋषिकेशो। देवदत्तम् धनञ्जयः। देवदत्तम् धनञ्जयः। देवदत्तम् धनञ्जयः। पौण्ड्रम् दद्मौ महाशङ्खम्। पौण्ड्रम् दद्मौ महाशङ्खम्। पौण्ड्रम् दद्मौ महाशङ्खम्। भीमकर्मा वृकोदरः। भीमकर्मा वृकोदरः। भीमकर्मा वृकोदरः। अनन्तविजयम् राजा। अनन्तविजयम् राजा। अनन्तविजयम् राजा। कुन्तीपुत्रो युधिष्ठिरः। कुन्तीपुत्रो युधिष्ठिरः। कुन्तीपुत्रो युधिष्ठिरः। नकुलः सह देवश्च। नकुलः सह देवश्च। नकुलः सह देवश्च। सुघोषमणिपुष्पकौ। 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 सघोषोधार्तराष्ट्राणाम्। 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 हृदयानि व्यदारयत्। हृदयानि व्यदारयत्। हृदयानि व्यदारयत्। नभश्च पृथिवीम् चैव। नभश्च पृथिवीम् चैव। नभश्च पृथिवीम् चैव। तुमुलोऽभ्यनुनादयन्। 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 अथ व्यवस्थितान् दृष्ट्वा। अथ व्यवस्थितान् दृष्ट्वा। अथ व्यवस्थितान् दृष्ट्वा। धार्तराष्ट्रान् कपिध्वजः। धार्तराष्ट्रान् कपिध्वजः। धार्तराष्ट्रान् कपिध्वजः। प्रवृत्ते शस्त्रसम्पाते। प्रवृत्ते शस्त्रसम्पाते। प्रवृत्ते शस्त्रसम्पाते। धनुरुद्यम्य पाण्डवः। धनुरुद्यम्य पाण्डवः।
धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् ऋषिकेशं तदा वाक्यम् ऋषिकेशं तदा वाक्यम् इदमाह महीपते इदमाह महीपते इदमाह महीपते अर्जुन उवाच अर्जुन उवाच अर्जुन उवाच सेनयोरुभयोर्मध्ये सेनयोरुभयोर्मध्ये रथं स्थापय मेऽच्युत रथं स्थापय मेऽच्युत रथं स्थापय मेऽच्युत यावदेता निरीक्षेऽहम् यावदेता निरीक्षेऽहम् योद्धुकामानवस्थितान् योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहम् ययेतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धे युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोण प्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टो विषीदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितम् सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं स्रंसते हस्तात् त्वच्चैव परिदह्यते न च शक्नोम्यवस्थातुम् भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयो अनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नो राज्यं भोगाः सुखानि च तयि मे अवस्थिता युद्धे
तैमेव स्थिता युद्धे प्राणान् त्यक्त्वा धनानि च प्राणां त्यक्त्वा धनानि च प्राणां त्यक्त्वा धनानि च आचार्याः पितरः पुत्राः आचार्या पितरः पुत्रास् आचार्या पितरः पुत्रास् तथैव च पितामहाः तथैव च पितामहः तथैव च पितामहः मातुलाः श्वशुराः पौत्राः मातुलाः श्वशुराः पौत्राः मातुलाः श्वशुराः पौत्राः श्यालाः सम्बन्धिनस्तथा शाला सम्बन्धिनस्तथा शाला सम्बन्धिनस्तथा एतान्न हन्तुमिच्छामि एतान्न हन्तुमिच्छामि एतान्न हन्तुमिच्छामि घ्नतोऽपि मधुसूदन घ्नतोऽपि मधुसूदन घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य अपि त्रैलोक्यराज्यस्य अपि त्रैलोक्यराज्यस्य हेतोः किं नो मही कृते हेतोः किं नो मही कृते हेतोः किं नो मही कृते निहत्य धार्तराष्ट्रान्नः निहत्य धार्तराष्ट्रान्नः निहत्य धार्तराष्ट्रान्नः का प्रीतिः स्यात् जनार्दन का प्रीतिः स्यात् जनार्दन का प्रीतिः स्यात् जनार्दन पापमेवाश्रयेदस्मान् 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 अत्वैतानाततायिनः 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 तस्मान्नार्हा वयं हन्तुम् तस्मान्नार्हा वयं हन्तुम् तस्मान्नार्हा वयं हन्तुम् धार्तराष्ट्रान् सबान्धवान् धार्तराष्ट्रान् सबान्धवान् धार्तराष्ट्रान् सबान्धवान् स्वजनं हि कथं हत्वा स्वजनं हि कथं हत्वा स्वजनं हि कथं हत्वा सुखिनः स्याम माधव सुखिनः श्याम माधव सुखिनः श्याम माधव यद्यप्येतेन पश्यन्ति यद्यप्येतेन पश्यन्ति यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः लोभोपहत चेतसः लोभोपहत चेतसः कुलक्षयकृतं दोषम् कुलक्षयकृतं दोषम् कुलक्षयकृतं दोषम् मित्रद्रोहे च पातकम् मित्रद्रोहे च पातकम् मित्रद्रोहे च पातकम् कथं न ज्ञेयमस्माभिः कथं न ज्ञेयमस्माभिः कथं न ज्ञेयमस्माभिः पापादस्मान् निवर्तितुम् पापादस्मान् निवर्तितुम् पापादस्मान् निवर्तितुम् कुलक्षयकृतं दोषम् कुलक्षयकृतं दोषम् कुलक्षयकृतं दोषम् प्रपश्यद्भिर्जनार्दन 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 कुलक्षये प्रणश्यन्ति कुलक्षये प्रणश्यन्ति कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः कुलधर्माः सनातनः कुलधर्माः सनातनः धर्मे नष्टे कुलं कृत्स्नम् धर्मे नष्टे कुलं कृष्णम् धर्मे नष्टे कुलं कृष्णम् अधर्मोऽभिभवत्युत अधर्मो विभवत्युत अधर्मो विभवत्युत अधर्माभिभवात् कृष्ण अधर्माभिभवात् कृष्ण अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः प्रदुष्यन्ति कुलस्त्रियः प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय स्त्रीषु दुष्टासु वार्ष्णेय स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः जायते वर्णसङ्करः जायते वर्णसङ्करः सङ्करो नरकायैव सङ्करो नरकायैव सङ्करो नरकायैव कुलघ्नानां कुलस्य च कुलघ्नानां कुलस्य च कुलघ्नानां कुलस्य च पतन्ति पितरो येषाम् पतन्ति पितरो येषाम् पतन्ति पितरो येषाम् लुप्तपिण्डोदकक्रियाः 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 दोषैरेतैः कुलघ्नानाम् दोषैरेतैः कुलघ्नानाम् दोषैरेतैः कुलघ्नानाम् वर्णसङ्करकारकैः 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 उत्साद्यन्ते जातिधर्माः उत्साद्यन्ते जातिधर्माः उत्साद्यन्ते जातिधर्माः कुलधर्मा च शाश्वताः कुलधर्माश्च शाश्वताः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणाम् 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 मनुष्याणां जनार्दन मनुष्याणां जनार्दन मनुष्याणां जनार्दन नरके नियतं वासो नरके नियतं वासो नरके नियतं वासो भवतीत्यनुशुश्रुम भवतीति अनुशुश्रुमा भवतीति अनुशुश्रुमा अहो बत महत्पापम् अहो बत महत्पापम् अहो बत महत्पापम् कर्तुम् व्यवसिता वयम् कर्तुम् व्यवसिता वयम्
कर्तुम् व्यवसिता वयम् यद्राज्यसुखलोभेन यद्राज्यसुखलोभेन हन्तुम् स्वजनमुद्यताः हन्तुम् स्वजनमुद्यताः यदि मामप्रतीकारम् अशस्त्रम् शस्त्रपाणयः अशस्त्रम् शस्त्रपाणयः धार्तराष्ट्रारणे हन्युस् तन्मे क्षेमतरम् भवेत् तन्मे क्षेमतरम् भवेत् सञ्जय उवाच सञ्जय उवाच एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य सशरम् चापम् शोकसंविघ्नमानसः हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे